प्रधानमंत्री नरेंद्र मोदी अद्य प्रभृति राष्ट्रीय जनतांत्रिक संघटनस्य ससांसद समूहम् उपवेशनं करिष्यति। आगामि लोकसभा निर्वाचनस्य रणनीतिविषये करिष्यति चर्चाम्। उपवेशनम् एतत् अगस्ट मासस्य 10 दिनाङ्कं यावत् प्रचलिष्यति। अनेके केन्द्रीय मन्त्रिणः अत्र समुपवेशने स्युः प्रतिभागिनः। संसदः प्रावृट् सत्रे अद्य अनेकानि महत्वपूर्ण विधायि कार्याणि सूचिबद्धानि सन्ति। ऐषमः जन्म मृत्यु पंजीकरण संशोधन विधेयकम्, ऐषमः चलचित्रांकन संशोधन विधेयकं च उद्दिश्य लोकसभायां स्यात् चर्चानुष्ठानम्। अपरत्र राज्यसभायाम् अपि वन संरक्षण विधेयकं समेत्य विधेयकान्तरेषु स्यात् चर्चा प्रस्तावः। मणिपुरे शान्तेः पुनः स्थापनार्थं केन्द्र राज्य प्रशासनयोः प्रयत्नाः निरन्तरं प्रचलन्ति। राज्यपालः समसूचयत् यत् जनसमस्या विषये सा सम्पूर्णतः समीक्षते। आपत् प्रतीकारमुद्दिश्य सौविध्य प्रापयितृ शिविरेषु सर्वाणि आवश्यक वस्तूनि प्रदातुम् अधिकारिभ्यः प्रदत्ताः निर्देशाः। भारतस्य G20 इत्येतस्य अध्यक्षताक्रमे अद्य प्रभृति T20 इत्येतत् समन्वितस्य शिखरसम्मेलनस्य मैसूरुनगरे आरम्भः। जागतिकाः कार्यदलस्य सदस्याः नीतिविशेषज्ञाः च त्रिदिवसीये सम्मेलने एतस्मिन् भागं गृह्णन्ति। अर्थशास्त्रं, वाणिज्यम्, अङ्कीयरूपान्तरणं च समेत्य अनेकेषु प्रकरणेषु स्यात् विचारः अत्र। महाराष्ट्रगतम् एकनाथ शिंदे समूहम् उद्दिश्य निर्वाचनायोगकृतं शिवसेना दलीयम् आधिकारिकस्तर प्रापणम् अद्य उच्चतमन्यायालये श्रावयिष्यते। उद्धव समूहस्य एतत् प्रकरणपरां याचिकां निरस्तुं तावत् अध्यर्थना। ऋतुविज्ञान विभागेन आगामिषु 5 दिवसेषु देशस्य पूर्वोत्तर पूर्व मध्यभागेषु प्रचंड वृष्टेः पूर्वानुमानमस्ति सम्प्रकाशितम्। अद्य झारखंड ओडिशा राज्ययोः अत्यधिक वृष्टेः संभावना। कोंकण क्षेत्रे, गोवा राज्ये, मध्य महाराष्ट्र क्षेत्रे च मध्यमतः अधिक वृष्टेः पूर्वानुमानम्। नाइजर देशे सैन्यबल विहित शासन परिवर्तनस्य समर्थनं कुर्वन्तः जनाः फ्रांस देशस्य दूतावासम् उद्दिश्य कृतवन्तः आक्रमणम्। समर्थकैः पुतिन इत्येतन्नाम आलक्ष्य जयघोषः कृतः। तत्यारक्षिवृन्देन प्रदर्शकानां विकीर्णनार्थम् अश्रुवायुगोलकप्रहाराः कृताः। क्रिकेट क्रीडायाः प्रथितायाम् एशेज इत्येतस्यां श्रृङ्खलायाम् अद्य पञ्चमनिकषस्य पञ्चमे अन्तिमे च दिने सङ्घट्टः रोमाञ्चपूर्णः। ऑस्ट्रेलियादलाय अपेक्षिताः अद्य 49-200 धावनाङ्काः। अथ इंग्लैंड दलाय अपेक्षते 10 स्तोभानाम् अधिग्रहणम्। श्रृङ्खलायां तावत् अधुना ऑस्ट्रेलियादलं भजते अग्रत्वम्। अभिवादे, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीटी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य प्रभृति राष्ट्रीय जनतांत्रिक संघटनस्य ससांसद समूहम् उपवेशनं करिष्यति। आगामि लोकसभा निर्वाचनस्य रणनीतिविषये करिष्यति सः अत्र चर्चाम्। उपवेशनम् एतत् अगस्ट मासस्य 10 दिनाङ्कं यावत् प्रचलिष्यति। पश्चिमोत्तरप्रदेशस्य बुन्देलखण्डस्य ब्रजक्षेत्रस्य च सांसदैः सह समुपवेशनस्य एतस्य आरम्भः भविष्यति। भाजपा दलीय सूत्रानुसारं पूर्वं मंगलवासरे दिल्ल्यां भाजपा दलीय नेतॄणाम् उपवेशने अन्यस्मिन् एनडीए इत्यस्य सांसदानां 10 समूहेषु के समाविष्टाः भविष्यन्ति इति निर्णयः जातः। साम्प्रतं एनडीए इत्येतस्य संसदीय क्षेत्राणाम् आधारेण सांसदानां 10 समूहाः निर्मिताः सन्ति। अद्यतनं यावत् समुपवेशनं महाराष्ट्रसदने सायं 6:15 समारब्धं स्यात्, यत्र भाजपा इत्येतस्य दलस्य राष्ट्रीय अध्यक्षः जेपी नड्डाः, रक्षामन्त्री राजनाथ सिंहः, गृहमन्त्री अमित शाहः अपि अत्र समुपवेशने भागं गृह्णीयुः।
अत्रैव द्वितीयचरणगते समुपवेशने पश्चिमबंगाल, झारखंड, ओडिशा राज्यानाम् एनडीए इत्यस्य सांसदाः अपि प्रतिभागितां कुर्युः। एतत् समुपवेशनं संसद्भवने सायं 7 भविष्यति। अमितशाहः, राजनाथसिंहः च अस्मिन् उपवेशने संलग्नो भविष्यतः। सूत्रद्वारा उक्तं यत् जेपी नड्डा इत्येतस्मै केन्द्रीयमन्त्रिभिः नितिन गडकरी, अमितशाह, राजनाथसिंह इत्येतैः सह एनडीए इत्यस्य नेतृभिः सह अपि समन्वयस्य दायित्वं न्यस्तं भविष्यति। ध्यातव्यमस्ति यत् भाजपादलीये नेतृत्वे एनडीए इत्यत्र 38 दलानि समाविष्टानि सन्ति। संसदः प्रावृट् सत्रे अद्य अनेकानि महत्वपूर्णानि विधायि कार्याणि सूचिबद्धानि सन्ति। अत्र ऐषमः जनमृत्यु पंजीकरण संशोधन विधेयकम्, ऐषमः एव चलचित्रांकन संशोधन विधेयकं च उद्दिश्य लोकसभायां चर्चानुष्ठानं स्यात्। अपरत्र राज्यसभायाम् अपि वन संरक्षण विधेयकं समेत्य विधेयकान्तरेषु चर्चा प्रस्तावः स्यात्। मणिपुरस्य राज्यपालपदासीना अनसूया उइके इत्येषा उक्तवती यत् राज्ये यथाशीघ्रं शान्तिस्थितिं स्थापयितुम् अथ तत्रत्य समग्रपरिवेशं सामान्यं कर्तुं केन्द्रराज्यप्रशासनयोः प्रयत्नाः निरन्तरं प्रचलन्ति इति। कांग्रेसदलस्य नेतुः अधीर रंजन चौधरी इत्येतस्य नेतृत्वे विपक्षिदलानाम् 21 सांसदानाम् एकेन प्रतिनिधिमण्डलेन ह्यः राजभवने राज्यपालवर्यया सह मेलनम् अनुष्ठितम्। अथ राज्यस्य प्रत्यग्रस्थितिविषये स्वपक्षतः अपि अवगमनं कारितम्। ध्यातव्यमस्ति यत् प्रतिनिधिमण्डलम् एतत् दिनद्वयीययात्राक्रमे इम्फालनगर्यां प्राप्तमासीत्। एतेन चन्द्रचूडपुर, विष्णुपुर, इम्फाल पश्चिम इत्येतेषु स्थितानां सौविध्यप्रदातृशिबिराणां यात्रा कृता। तावत् प्रतिनिधिमण्डलस्य यात्रा एषा सम्पन्ना जाता अस्ति। अथ राज्यपालवर्यायै सम्बद्धं ज्ञापनमपि प्रदत्तमस्ति। एतदेव ज्ञापनमुद्दिश्य राज्यपालवर्या समसूचयत् यत् जनसमस्याविषये सा सम्पूर्णतः समीक्षते। आपत्प्रतीकारमुद्दिश्य सौविध्यप्रापयितृशिबिरेषु सर्वाणि आवश्यकवस्तूनि प्रदातुम् अधिकारिभ्यः अपि निर्देशाः प्रदत्ताः सन्ति। T20 इति शिखरसम्मेलनं थिंक इंडिया इत्येतस्मै अद्भुतः कार्यक्रमः अस्ति। T20 इति शिखरसम्मेलनम् अद्यारभ्य अगस्ट मासस्य 2 दिनं यावत् मैसूरु नगरे भविष्यति। T20 इति वस्तुतः G20 इत्यस्य आधिकारिकः समायोजनसमूहः अस्ति। एषः हि समूहः G20 इत्येतस्मै प्रासङ्गिकेषु नीतिगतप्रकरणेषु चर्चायै उच्चस्तरीयैः विशेषज्ञैः सह चिन्तनगणरूपेण कार्यं करोति। T20 इत्यत्र चिन्तितानाम् अंशानाम् अनुशंसा नीतिरूपेण अत्र निर्मीयते। विश्वस्य प्रतिष्ठितानां टास्क फोर्स इत्येतेषां सदस्यानां नीतिविशेषज्ञानां च सम्मेलनम् अत्र भविष्यति। एतादृशं मेलनम् आंकिकीय परिवर्तन, व्यापकार्थशास्त्र, व्यापार, पर्यावरण, जीवनशैली, हरित संक्रमण, वैश्विक वित्तीय व्यवस्था, बहुपक्षवाद प्रभृति प्रकरणानि समेत्य भारतस्य G20 इत्येतस्य अध्यक्षतायाः अन्तर्गतं प्राथमिकतासु विचारान् अन्तर्दृष्टिं च सामूहिकरूपेण प्रदर्शयितुम् अवसरं कल्पते। G20 इत्येतस्य एव आधिकारिकः समूहः अस्ति सिविल 20 अर्थात् नागर 20 समूहः इति। C20 इत्येतस्य शिखरसम्मेलनमद्य समाप्तिं याति। यद्धि जुलै मासस्य 29 दिनाङ्कतः जयपुरे प्रवर्तते। एतस्मिन् आयोजने 16 कार्यसमूहः व्यापकरूपेण विकसितान् नीतिगतप्रस्तावान् प्रस्तोष्यति। C20 इत्येतस्य शिखरसम्मेलनस्य उद्घाटने प्रमुखगणमान्याः अपि सम्मिलिताः भवन्। अवधातव्यमस्ति यत् सिविल 20 इत्येतस्य 3 दिवसीये शिखरसम्मेलने 700 प्रमुखाः राष्ट्रियाः अन्ताराष्ट्रियाः च प्रतिनिधयः सहभागं कुर्वन्तः सन्ति। तत्रैव C20 शिखरसम्मेलनस्य समापनसमारोहे अद्य राजस्थानस्य माननीयः राज्यपालः कलराज मिश्रः, राजस्थानस्य पूर्वमुख्यमन्त्रिपदासीना वसुन्धरा राजेः अथ च भारते G20 इत्येतस्य शेरपा इति अमिताभकान्तः सम्मिलिताः भविष्यन्ति। मन की बात इत्येतस्मिन् कार्यक्रमे गते रविवासरे प्रधानमन्त्री स्वतन्त्रतायाः अमृतकालप्रसङ्गे विहितानां विविधानाम् आयोजनानाम् उल्लेखं कृतवान्। तत्र क्रमे प्रधानमन्त्री तिरुपतौ आयोजितस्य राष्ट्रिय संस्कृत सम्मेलनस्य अपि उल्लेखं कृतवान्। आजादी के 75 साल पूरे होने के अवसर पर हम सभी
पूरे उत्साह से अमृत महोत्सव मना रहे हैं। अमृत महोत्सव के दौरान देश में करीब करीब 2 लाख कार्यक्रमों का आयोजन किया गया है। ये कार्यक्रम एक से बढ़कर एक रंगों से सजे थे, विविधता से भरे थे। इन आयोजनों की एक खूबसूरती ये भी रही, इनमें रिकॉर्ड संख्या में युवाओं ने हिस्सा लिया। इस दौरान हमारे युवाओं को देश की महान विभूतियों के बारे में बहुत कुछ जानने को मिला। पहले कुछ महीनों की बात करें तो जन भागीदारी से जुड़े कई दिलचस्प कार्यक्रम देखने को मिले। ऐसा ही एक कार्यक्रम था दिव्यांग लेखकों के लिए राइटर मीट का आयोजन। इसमें रिकॉर्ड संख्या में लोगों की सहभागिता देखी गई। वहीं आंध्र प्रदेश के तिरुपति में राष्ट्रीय संस्कृत सम्मेलन का आयोजन हुआ। एकनाथ शिंदे समूहाय आधिकारिक शिवसेना पदवीं प्रदातुं निर्वाचनायोगस्य निर्णयस्य विरुद्धम् उद्धव समूहस्य याचिकाम् आलक्ष्य अद्य उच्चतमन्यायालये श्रावणं भविष्यति। फेब्रुवरी मासस्य 17 दिनाङ्के निर्वाचनायोगेन शिवसेनायाः नाम प्रतीकं च प्रयोक्तुं शिंदे समूहाय अनुमतिः दत्ता आसीत्। तदनन्तरम् उद्धव समूहेन आयोगस्य एतस्य निर्णयस्य विरुद्धम् उच्चतमन्यायालये याचिका उपस्थापिता अस्ति। अत्र निर्वाचनायोगस्य निर्णयं निरस्तुम् आग्रहः कृतः अस्ति। मुख्य न्यायाधीशः डी.वाई. चन्द्रचूडः, न्यायाधीशः पी.एस. नरसिंहः च स्वीय संयुक्तपीठिकायां प्रकरणमेतत् उद्दिश्य श्रावणकार्ये निर्धारितौ स्तः। ऋतुविज्ञान विभागेन आगामिषु 5 दिवसेषु देशस्य पूर्वोत्तर पूर्वमध्यभागेषु प्रचण्डवृष्टेः पूर्वानुमानं सम्प्रकाशितम् अस्ति। अद्य झारखण्ड ओडिशा राज्ययोः अत्यधिकवृष्टेः सम्भावना ऋतुविज्ञान विभागेन सूचिता अस्ति। कोङ्कणक्षेत्रे, गोवाराज्ये अपि च महाराष्ट्र मध्यवर्ती क्षेत्रे मध्यमतः अधिकवृष्टेः पूर्वानुमानं संसूचितम् अस्ति। नाइजर देशे सैन्यबलविहित शासन परिवर्तनस्य समर्थनं कुर्वन्तः जनाः फ्रांस देशस्य दूतावासम् उद्दिश्य आक्रमणं विहितवन्तः। समर्थकैः पुतिन् इत्येतन्नाम आलक्ष्य जयघोषः कृतः। तत्रत्यारक्षिवृन्देन प्रदर्शकानां विकीर्णनार्थम् अश्रुवायुगोलकप्रहाराः अपि कृताः। पाकिस्तानदेशे खैबर पख्तूनख्वा इत्येतस्मिन् प्रान्ते राजनीतिकप्रचारयात्रायां विस्फोटः जातः आसीत्। तत्र विस्फोटे मृतानां संख्या विवर्ध्य 44 अभवत्। सहैव शताधिकाः च जनाः व्रणिताः जाताः। विस्फोटः एषः उत्तरपश्चिम बाजौर जनपदस्य खारनगरे जमियत उलेमा ए इस्लाम फजल इति दलस्य कार्यकर्तॄणां सभायां जातमासीत्। तत्र सम्मेलने 400 दलीयकार्यकर्तारः एकत्रिताः आसन्। क्रिकेट क्रीडायाः प्रथितायाम् एषेज् इत्येतस्यां शृङ्खलायाम् अद्य पञ्चमनिकषस्य पञ्चमे अन्तिमे च दिने सङ्घट्टः रोमाञ्चपूर्णः भविष्यति। अद्य 49 धावनाङ्काः ऑस्ट्रेलिया-दलाय अपेक्षिताः सन्ति। अथ इंग्लैण्ड-दलाय तु 10 स्तोभानाम् अधिग्रहणमेव अपेक्षते। शृङ्खलायां तावत् अधुना ऑस्ट्रेलिया-दलमेव अग्रत्वं भजते। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।